द्वादशस्कन्धः अथ तृतीयोऽध्यायः थर्ड चैप्टर फ्रॉम श्लोक 1 श्रीशुक उवाच दृष्ट्वात्मनिजये व्यग्रान् नृपान् हसति भूरियम् दृष्ट्वात्मनिजये व्यग्रान् नृपान् हसति भूरियम् अहो मा विजिगीषन्ति मृत्योः क्रीडनका नृपाः काम एष नरेन्द्राणां मोघस्याद्विदुषामपि येन फेनोपमे पिण्डे एति विश्रम्भिता नृपाः पूर्वं निर्जित्य षड्वर्गं जेष्यामो राजमन्त्रिणः ततः सचिव पौरात्त करीन्द्राणस्य कण्टकान् एवं क्रमेण देष्यामः पृथ्वीं सागरमेखलाम् इत्याशा बद्धहृदया न पश्यन्ति अन्तिकेन्तकम् इत्याशा बद्धहृदया न पश्यन्ति अन्तिकेन्तकम्
समुद्रावरणां जित्वा मां विशन्ति अब्धिमोजसा यदात्मजयस्यैतन् मुक्तिरात्मजये फलम् विसृज्यैव मनवः तत्सुताश्च कुरुद्वः गता यथा गतं युद्धे तां मां देष्यन्त्यबुद्धयः मत्कृते पितृपुत्राणां भ्रातॄणां चापि विग्रहः जायते ह्यसतां राज्ये ममता बद्धचेतसाम् ममैवेयं मही कृत्स्ना न ते मूढेति वादिनः वर्धमानामितो गृह्णन्ति म्रियन्ते मत्कृते नृपाः ऋतुः पुरूरभागादिः नहुषो भरतोऽर्जुनः मान्धाता सगरो रामः खट्वाङ्गो दुन्दुहारगुः Kadva
दीनबिन्दुर्ययातिश्च शर्यातिः शन्तनुर्गयः शर्यातिः शन्तनुर्गयः भगीरथः कुवलयाश्वः ककुस्तो नैषधो नृगः हिरण्यकशिपुर्वृत्रः रावणो लोकरावणः नमुचिः शम्बरो भौमः हिरण्याक्षोऽथ तारकः अन्ये च बहवो दैत्या राजानो ये महेश्वराः सर्वे सर्वविदः शूराः सर्वे सर्वजितो जिताः ममता मय्यवर्तन्त कृत्वोचैर्मर्त्यधर्मिणः तथा वशेषाः कालेन ह्यकृतार्था कृता विभो कथा इमास्ते कथिता महीयसा विताय लोकेषु यशः परेयुषाम् विज्ञान वैराग्य विवक्षया विभो वचो विभूतिर्न तु पारमार्थ्यम् यस्तुत्तमश्लोकगुणानुवादः
संगीयते भीक्ष्णममङ्गलघ्नः तमेव नित्यं शृणुयादभीक्ष्णम् कृष्णे मला भक्तिमवीप्समानः राजोवाच केनोपायेन भगवन् कलेर्दोषान् कलौ जनाः विदमिष्यन्त्युपचितान् तन्मे ब्रूहि यथा मुने युगानि युगधर्माश्च मानं प्रलयकल्पयोः कालस्य ईश्वररूपस्य गतिं विष्णोर्महात्मनः श्री अरगे नमः।